शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्माद्यस्य यदोन्वयाति तरतच्चार्तेषु विघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृतां यदा विनिमयो यत्र सर्गो मृषा दाम्ना स्वेन सदा निरस्तकुहकं सत्यं वरं धीमहि धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदा वेद्यं वास्तवमत्र वस्तु शिवदं तावत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते त्रिकृतिभिः शुश्रूषुभिस्तक्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुधं पिबद भागवतं रसमालयं मुहुरघोरसिगा भुवि भावुकाः नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् यं प्रप्रचन्दमनुपेदमपेदकृत्यं द्वैपायनो विरहकादर आजुगाव पुत्रेति तन्मयतयोतरवोऽभिनेदु तं सर्वबोधहृदयं मुनिमानतोऽस्मि यस्वानुभावमखिलश्रुतिसारमेघम् अध्यात्मभं तदितीर्षितां तमोदं संसारिणां करुणयाक पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां मूगं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमकं वन्दे परमानन्दमाधवं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति देवे सहदैविः वेदै साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थितगद्गदेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुःसुर असुरगणा देवाय तस्मै नमः कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासतां पुरतो मम भूतैर्महद्भिर्य इमा पुरो विभुर्निर्माय शेदे यदमूषु पूरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृशिष्ट भगवान् वचांसि मे सच्चिदानन्दरूपाय विश्वोत्पत्त्यधिकेदवे तावत्रय विनाशाय श्रीकृष्णाय वयं नमः अथ द्वादशोऽध्यायः ऋषिरुवाच एवं जिहास्यो नृपतेखमाजौ मृत्युं वरं विजयान् मन्यमानः शूलं प्रगृह्याभ्यपतत् सुरेन्द्रं यदा महापुरुषं कैडभोत्सु तदो युगान्तान्तिकठोरजिह्व आविद्यं शूलं तरसारुरेन्द्रः क्षिप्त्वा महेन्द्राय विनद्य वीरो हदोऽसि पापेतिरुषा जगाद क आपतत्तद्विचलद्गृहेस्तव किन्निरीक्ष्य दुष्प्रेक्ष्यमजात विक्लवः वज्रेण वज्री शतपर्वाणिच्चन अद्भुतं च तस्योरगराजभोगं छिन्नैकबाहु परिकेण वृत्रः संरब्ध आसाद्य गृहीत वज्रम् हनौ तदान्देन्द्रमधामरेवं वज्रं च हस्त्यान्यपदन्मनुखोनः वृत्रस्य कर्मादिमहाद्भुतं तत् सुरासुराचारणसिद्धसङ्काका अभुजयस्तत्पुरुहूतः सङ्कटं निरीक्षकाकेति विशुक्रशुर्भृशम् इन्द्रो न वज्रं गृहचे विलज्जित अच्युतं स्वस्तदादिरधरिसन्निधौ पुनः तमाकवृत्रो हर आतवज्रो जहीश्वसत्शत्रुं न विषादकालः युयुत्सदां कुत्रचिदादयायिनां जयत्सदैकत्र न वै परात्मनां विनैकमुत्पत्तिलयस्थितीश्वरं सर्वज्ञमाद्यं पुरुषं सनातनं लोकासबालायस्ये मे श्वसन्ति विवशावशे द्विजा इव शिजा बद्धाः सकाल इह कारणम् ओजस्सहोबलं प्राणम् अमृतं मृत्युमेव च तमज्ञाय जनो खेदुम् आत्मानं मन्यते जडं यदा दारुमयी नारी यदा यन्द्रमयो मृगः एवं भूतानि मखवन्निशतस्राणि विद्धि भोः पुरुषप्रकृतिव्यक्तमात्मा भूतेन्द्रियाशयाः शक्नुवन्त्यस्य सर्गादौ न विदायदनुग्रहात् अविद्वानेवमात्मानं मन्यते नीमशीशरीश्वरं भूतैः सृजति भूतानि ग्रसते तानि तैः स्वयम् आयुश्रीकीर्तिरैश्वर्यम् आशिषत्पुरुषस्य याः भवन्त्येव हि तत्काले तदानीचोर्विपर्ययः तस्मादकीर्तियशस्सोर्जयापजयरोपरपि समस्यात् सुखदुःखाभ्यां मृत्युजीवितयोस्तदा सत्त्वं रजस्तम इति प्रकृतेर्नात्मनो गुणाः तत्र साक्षिणमात्मानं यो वेदन्न स बध्यते पश्य मां निर्जितं शक्र वृक्नायुद्धभुजं वृते कडमानं यथा शक्ति तव प्राणजिहीर्षया प्राणग्लहोऽयं समर इक्ष्वक्षो वाहनासनः अत्र न ज्ञायते मृष्य जयो मुष्य पराजयः श्रीशुक उवाच इन्द्रो वृत्रवच श्रुत्वा गदागिलीकं पूजयत् गृहीतवज्रप्रहः संस्थ आह गतविस्मयः
इंद्र उवाच अको दानवसिद्धोऽसि यस्य ते मतिरीदृशै भक्त सर्वात्मनात्मानं सुहृदं जगदीश्वरं भवानतार्षिन्मायां वै वैष्णवीं जनमोहिनीं यद्विहायासुरं भावं महापुरुषदां गतः कल्विद्वं महदाश्चर्यं यद्र च प्रकृतेस्तव वासुदेवे भगवति सत्त्वात्मनि दृढामतिः यस्य भक्तिर्भगवति हरौ श्रेयसेश्वरः मृक्रीडतो मृदाम्बोधौ किं शुद्रैखादकोदकैः श्रीशुक उवाच इति ब्रुवाणवन्योन्यं धर्मजिज्ञासया नृप युयुधादे महावीर्या विन्दवृत्रौ युधापदी आविद्यपरिखं वृत्रः कार्षणाय समन्विन्दमः इन्द्राय प्राहिणोत्कोरं वामहस्तेन मारिष सद्वृत्रस्य परिखं करं च करभौममं चिच्छेदयुगपद्देवो वज्रेण शतपर्वणाम् दौर्भ्यान्मोत्कृतमूलाभ्यां बभौ रक्तस्रवोऽसुरः छिन्नपक्षो यदा गोत्रः काद्भ्रष्टो वज्रिणाहतः कृत्वा दरां हनं भूमौ दैत्यो दिव्यत्तरां हनुं नभो गम्भीरवक्त्रेण लेलिहोल्बणजिह्वयां दंशाभिकालगद्भाभिर्ग्रसन्निव जगत्त्रयम् अधिमात्रमहाकाय आक्षिपं स्तरसा गिरिन् गिरिराट्पादचारीव पद्यान् निरञ्जरन् महीं जग्रासास समासाद्य वज्रिणीं सखवाकनं महाप्राणो महावीर्यो महासर्प इव द्विपं वृत्रग्रस्तं तमालक्ष्य सप्रभाजापतयः हा कष्टम् इति निर्विण्णा चुक्षुक्रूं समहर्षयः निगीर्णोऽप्यः सुरेन्द्रेण नम्ममारोदरं गतः महापुरुषसन्नद्धो योगमायाबलेन च भित्त्वा वज्रेण तत्कुक्षिं निष्क्रम्य बलद्विभुः उच्चकर्तः शिरस्तो शत्रोर्गिरिशृङ्गमभिजसौ वज्रस्तो तत्कन्दरमाशु वेगः कृन्दन् समन्दात् परिवर्तमानः न्यपादयत्तावद्धकर्णगेण यो ज्योतिषामयने वार्त्रहत्ये तदा चखे दुन्दुभयो विनेदुर्गन्धर्वसिद्धा समहर्षि शङ्काः वार्त्रघ्नलिङ्गै स्तमभिष्टुवान् मन्दिर्मुदा कुसुमैरभ्यवर्षन् वित्रस्य देह निष्क्रान्तम् आत्मज्योतिरिमन्दिरः पश्यतां सर्वलोकानाम् अलोकं समपद्यत इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे वृत्रबद्धो नाम द्वादशोऽध्यायः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द थैंक यू